श्रीवेंकटाचलाधीशं श्रियाध्यासितवक्षसं श्रुतचेतनमन्दारं श्रीनिवासमहं भजे। विश्ववैदिक सम्मेलनम् इति नाम्ना इदं सम्मेलनं प्रचलति। द्वितीयेऽस्मिन् दिने पूर्वं प्रयोक्तारः स्वस्व पत्र प्रस्तुतिं कृतवन्तः। इदानीम् अहं वेदोक्त सापिण्य विज्ञानम् इत्यमुम् अंशमधिकृत्य किञ्चित् प्रस्तौतुम् इच्छामि। तत्र सापिण्यम् इति कश्चन सम्बन्धः सूत्रकारैः शास्त्रकारैः प्रतिपादितः। तत्र आदौ सापिण्यं नाम किम् इति जिज्ञासायां समानः एकः पिण्डः यस्याः सा सपिण्डाः इति एकदेह अन्वयः यत्र भवति तत्र सापिण्यं वर्तते इति प्रतिपादितं। तत्र संयोगवत् व्यासज्यवृत्ति उभयनिरूपितम् एकमेव सापिण्यम् इति शास्त्रकारैः विवाह विषये सापिण्य शब्दार्थ निरूपणावसरे प्रतिपादितं वर्तते। सामान्यतया असपिण्डा च या मातुः इत्यादिना मातुः असपिण्डा या कन्या भवति सा परिणीया इति शास्त्रकारैः प्रतिपादितम्। एवं वरविषयेपि एतैरेव गुणैर्युक्तः इत्यादिना यः वरः असपिण्डः भवति सः विवाहयोग्यः भवति इति शास्त्रकारैः उक्तं वर्तते। तत्र असपिण्डा च या मातुः इत्युक्तत्वात् मातुः असपिण्डा चेत् स्वस्य प्रकारान्तरेण सा सपिण्डा भवति, परन्तु नाम वरात् सा असपिण्डा भवति, परन्तु कन्यायाः सः सपिण्डः भवति। तथापि सापिण्यचक्रं वर्तते। उपरि तन विषये तदपि प्रस्तुतुम् इच्छामि। तदानीं तु सः विवाहयोग्यो वा न वा इति एकः प्रश्नः। कदाचित् कन्यायाः वरः असपिण्डः भवति, वरस्य तु सा कन्या सपिण्डा भवति। तदानीं सा कन्या तत्र विवाहयोग्या भवति वा न वा इत्यत्र वरनिरूपितं कन्यायाम् एवं कन्यानिरूपितं च वरे पृथगेव सापिण्यं प्रतिपादितं वर्तते धर्मशास्त्रे। नाम संयोगवतु व्यासज्यवृत्ति उभयनिरूपितम् एकमेव सापिण्यं भवति इति तु न वक्तव्यम्। यतः अन्यतरतः निवृत्तेपि सापिण्ये तदानीमेव सापिण्य निवृत्तिः भवति इति वक्तुं शक्यते इति सापिण्यम् उभयथापि भवति इति। अतएव दाक्षिणात्यैः लिखितेषु सर्वेष्वपि धर्मशास्त्रग्रन्थेषु एकतः निवृत्तं सापिण्यम् अन्यतः न निवृत्तम् इति उल्लिख्यते। तस्मात् सा कन्या अविवाह्या इति। तस्मात् उभयतः अपि सापिण्य निवृत्तिः भवेत् इति च शास्त्रकाराणाम् आशयः वर्तते। तत्र किं नाम सापिण्यम्? सापिण्यम् इदम् इति वक्तुं कथं शक्यते इत्यत्र तस्य अर्थः अपि शास्त्रे प्रतिपादितः। तत्र
ఏకపిండ అన్వయ నిమిత్తకః వివాహాది ప్రతిబంధకः ఆదిశబ్దేన దాయः एवं तत्र आशूच विशेषमपि स्वीकर्तुं शक्यते। एकपिंड अन्वय निमित्तकः विवाहादि प्रतिबंधकः एवं पूर्णाशौच प्रयोजकः धर्म विशेषः सापिंड्यम् इति सापिंड्य लक्षणं प्रोक्तम्। तत्र पिंड शब्दः अनेकेष्वपि अर्थेषु वर्तते। पिंडः देहे जपापुष्पे निर्वापे सिह्निके तथा इति विश्वकोशे पिंड शब्दः तत्र जपापुष्पे निर्वापेपि प्रतिपादितः वर्तते। परन्तु अत्र देहविशेषे एव पिंड शब्दः प्रयुज्यते। तत्र सामान्यतया यस्य पुरुषस्य येन साकं शरीर अवयव अन्वयः भवति तत्सापिण्ड्यम् इति अस्माभिः वक्तुं शक्यते। तत्र शरीर अवयव अन्वयः येन भवति तेन साकं सापिण्यं भवति इति सामान्यतः यदि अस्माभिः उच्येत तदानीं तु ब्रह्मणापि सापिण्यं भवति अस्माकं। कथमित्युक्तौ ततः एव वयं सर्वे आरब्धाः। तस्मात् तेन साकं कदाचित् केनचित् प्रकारेण शरीर अवयवान्वयः अस्माकं भवत्येव। तेन सर्वेपि सपिण्डाः एव भवन्ति, एकोपि असपिण्डः न लभ्येत। तस्मात् पंचमात् सप्तमादूर्ध्वं सापिण्ड्य निवृत्तिः भवति इति शास्त्रे प्रतिपादितम्। मातृकुलात् मातृकुले पंचमात् एवं पितृकुले सप्तमात् सापिण्ड्य निवृत्तिः भवति इति। तस्मादेव लेपभाजश्चतुर्थाद्याः पित्राद्याः पिण्डभागिनः पिण्डदः सप्तमस्तेषां सापिण्ड्यं साप्तपूरुषम् इति सप्तपुरुषेष्वेव सापिण्ड्यं भवति इति सापिण्ड्यस्य अवधिश्च प्रोक्तः वर्तते शास्त्रे। इदानीं तत्र अस्य सापिण्ड्यस्य वेदे प्रस्तावः कृतो वा न वा इति जिज्ञासायां तत्र ऋग्वेदे यमयमी संवादे सापिण्ड्यस्य प्रस्तावः दृश्यमानः वर्तते। तत्र ओचित् सखायं सख्याववृत्याम् इत्यादि सूक्तेषु सापिण्ड्य प्रस्तावः कृतः। विशिष्य अस्मिन् सूक्ते यमयम्योः संवादः वर्तते। तस्मिन् संवादे तत्र यमी वदति यमं प्रति गत्वा सखायं गर्भवासात् आरभ्य सखीभूतं यमं सख्याय स्त्री पुरुष संपर्कजनित मित्रत्वाय आवर्तयामि इति वदति सा यमी यमं प्रति। तत्र पितुर्नपातमादधीत वेधा अधिक्षमि प्रतरन्ति ध्यानः इत्यत्र आभिमुख्येन स्थित्वा लज्जां परित्यज्य तत्संभोगं करोमि इति वदति यमी। यम तत्र यमः साक्षात् भ्राता वर्तते। तं प्रति गत्वा यमी वदति पितुः आवयोर्भविष्यतः पुत्रस्य पितृभूतस्य तव अर्थाय पृथ्वीस्थानीये ममोदरे प्रकृष्टं सर्वगुण उपेतं
गर्भलक्षणम अपत्यम प्रजापति दीध्यानः आवयोः अनुरूपस्य पुत्रस्य जननार्थम आवान् ध्यायन् आदधीत इति वदति सा। तदानीं यमः आत्मानं परोक्षीकृत्य यमीं प्रति उवाच, हे यमी, तव गर्भवासलक्षणेन सखीभूतः यमः ईदृशं त्वयोक्तं स्त्रीपुरुषलक्षणं सख्यं न कामयते। यतः यमी सलक्ष्म्या समानयोनित्वलक्षणा विषुरूपा भगिनीत्वात् विषमरूपा भवति। तस्मात् आवयोः सापिण्यं वर्तते, समान अवयव प्रत्यासक्तिश्च आवयोर्मध्ये वर्तते। तस्मात् अहं न करोमि इति वदति। तदानीं पुनरपि यमी यमं प्रति एवं वदति, उशन्ति घाते अमृतास एतदेकस्य चित्यजसं मर्त्यस्य इत्यादिना अस्मिन् मन्त्रे अयमर्थः उक्तः। हे यम, प्रसिद्धाः प्राजापत्यादयः देवाः अपि ईदृशं शास्त्रेण अपगम्यत्वेन उक्तं दुहितृ भगिन्यादि स्त्रीजातं कामयन्ते। तस्मात् अतः तव मनः चित्तम् अस्माकं मनसि निधायि अहं त्वां कामये, त्वां ममापि कामयस्व इति। मामपि कामयस्व इति। तदानीं पुनः यमः यमीं ब्रूते, पूर्वं प्रजापतिः न यत्पुरा चकृमा कद्ध न्यूनमृता वदन्तो अनृतं रपेम इत्यस्यां रुचि पुनः वदति। तत्र पूर्वं प्रजापतिः गमनम् अपरिमितं सामर्थ्य उपेतत्वात् कृतवान्, तथा वयं न अकुर्म इति। तदानीं पुनः यमी वदति, तत्र तव कामः अभिलाषः यमीं मां प्रति आगच्छतु, ममोपरि तव संभोगेच्छा जायताम् इति। तदानीं पुनः यमः वदति, आवयोः परस्परं सापिण्ड्यं वर्तते, तत् सापिण्ड्यात् आवयोः एवं संबंधः न भवेत् इत्यादिना। अत्र सापिण्ड्यं भवति द्वयोर्मध्ये, तस्मात् विवाहः न कर्तव्यः इत्यर्थः ज्ञायते। किमिदं सापिण्ड्यं नाम, सापिण्ड्यं सामान्यतया द्विविधं वर्तते, अवयव सापिण्ड्यं निर्वाप्य सापिण्ड्यं चेति। पूर्वोक्त वचन विशेषात् अवयव सापिण्ड्यं नाम एक शरीर अवयव प्रत्यासक्तिः यत्र वर्तते तद अवयव सापिण्ड्यम् इत्युच्यते। इदानीं तेन अवयव सापिण्ड्येन सपिण्डानां परस्परम् आशोचं भवति। एवं विवाह निषेधोपि प्रवर्तते। एवं दाय विभाग काले यदि सन्निहित सपिण्डः कोऽपि न भवति चेत् अथवा पुत्रादीनाम् अभावे अन्येषां सपिण्डानां कृते दाय विभागः क्रियते। तेभ्यः यद् धनम् अनेन आर्जितं तद् धनं सर्वं दीयते। तत्रापि सापिण्ड्यमेव प्रयोजकं भवति। तैः साकं सापिण्ड्यं वर्तते इति धनविभागोऽपि कर्तुं शक्यते इति। एवं रूपेण
इदं सापिण्ड्यम् अवयवसापिण्ड्यम् इत्युच्यते। तर्हि लोके वयं पश्यामः यदि गुरुः मृतश्चेत् शिष्यः त्रिरात्रम् आशौचं पालयति। एवं कश्चन सखा मृतश्चेत् तदानीमपि त्रिरात्रं सापिण्ड्यम् अयं त्रिरात्रम् आशौचं पालयति। कुत्र उक्तं? पूर्वं सापिण्ड्य लक्षण प्रतिपादन वेलायां मया प्रतिपादितम् आशौचादि संबंध प्रयोजकः इति। नाम यत्र सापिण्ड्यं वर्तते तत्रैव आशौचं भवति इति। यत्र यत्र सापिण्ड्यं तत्र तत्र आशौचम् इति अस्माभिः व्याप्तिः वक्तुं शक्यते। किम्? तत्र गोत्ररूपेण सापिण्ड्यं वक्तव्यं चेदपि सः मातृपक्षाद्वा अथवा पितृपक्षाद्वा यदि सन्निहितो वा विप्रकृष्टो वा सपिण्डो भवति तदानीमेव अस्माभिः सापिण्ड्यं वक्तुं शक्यते। शिष्यस्य गुरोश्च सखिनः एवं स्वस्य च तादृशसम्बन्ध अभावात् द्वयोर्मध्ये आशौचं कथं भवति? आशौचं भवेत् चेत् सापिण्ड्यम् अवश्यं भवेत्। तस्मात् गदाधर एवं माधव एवं हेमाद्रि इत्यादि आचार्यैः अन्यच्च सापिण्ड्यं प्रतिपादितं तदेव निर्वाप्य सापिण्ड्यम् इति। नाम अवयवसापिण्ड्यं सपिण्डेषु भवति, निर्वाप्य सापिण्ड्यं गुरौ एवं सखिनी एवं तत्र दत्ते एतेषु निर्वाप्य सापिण्ड्यं भवति। नो चेत् प्रतिगृहीतृकुले दत्तस्य साप्तपुरुषं सापिण्ड्यं भवति, जनककुले केवलं पित्रा एवं पितामहेन प्रपितामहेन सापिण्ड्यं भवति। तर्हि तस्मिन् वंशे अन्यस्य या पुत्रिका जायते तां परिणेतुं सः समर्थो भवेत् यदि निर्वाप्य सापिण्ड्यं नोच्येत। कैश्चित् शास्त्रकारैः निर्वाप्य सापिण्ड्यं न भवति, केवलम् अवयवसापिण्ड्यमेव भवति इति प्रतिपादितम्। अथापि निर्वाप्य सापिण्ड्यं यदि तत्र नाङ्गीक्रियते तर्हि गुरौ मृते किमर्थं तत्र आशौचपरिपालनं कर्तव्यं? पूर्वमेव शास्त्रे प्रतिपादितं यत्र यत्र सापिण्ड्यं भवति तत्र तत्रैव आशौचं भवति इति। अन्येष्वपि धर्मशास्त्रग्रन्थेषु सर्वत्रापि आशौचग्रन्थेष्वेव सापिण्ड्यं वर्तते चेत् आशौचं भवति, सापिण्ड्यं नास्ति चेत् आशौचं न भवति इत्यपि स्पष्टमुच्यते। इदानीं लोकेपि तथैव प्रचलति। यदि तत्र भागिनेयकस्य पत्न्याः माता मृता चेत् अयं सापिण्ड्यं आशौचं परिपालयति वा? न परिपालयति। किमर्थम्? आवयोः सापिण्ड्यं नास्ति इति वदति। एवं भावुकस्य पिता मृतश्चेत् सापिण्ड्यं परिपालयति वा? न परिपालयति। किमर्थमित्युक्ते आवयोः सापिण्ड्यं नास्ति इति वदति। एवं गुरौ मृते सापिण्ड्ये अभावे तर्हि किमर्थम् आशौचपरिपालनं कर्तव्यं? तस्मात् शास्त्रकारैः उक्तम् आशौचं सापिण्ड्यं द्विविधं भवति। अवयवान्वयो सापिण्ड्यमिति एकं सापिण्ड्यं, निर्वाप्य सापिण्ड्यमिति अपरं सापिण्ड्यं वर्तते। निर्वाप्य सापिण्ड्यान्तर्भूताः भवन्ति गुरुः एवं सखा दत्तकः एते सर्वेपि। एवं कदाचित् तत्र कारुण्य स्थानेषु विद्यमानाः बहवः भवन्ति, तत्र ऋक्चिन्नपि भवति, ऋक्चियेति। तस्यापि अनेन तत्र पिण्डदानं कर्तुं शक्यते। तेनापि निर्वाप्य सापिण्ड्यमेव प्रतिपादितम्। एवं तत्र ये वर्तन्ते अन्नदाता भयत्राता पञ्चैते पितरस्मृताः इत्यत्र पितृषु अन्नदाता प्रोक्तः एवं भयत्राता च प्रोक्तः। तयोः श्राद्धं कर्तुम् अयं प्रभवति।
तेषां मृतौ सापिण्य तत्र आशौचं च अनुष्ठेयं इति प्रतिपादितं। सापिण्ड्याभावे तेषां मरणे किमर्थम् आशौचं भवति, कथं भवति आशौचम् इत्युक्तौ तयोः साकं निर्वाप्य सापिण्ड्यं भवति। नाम अयं निर्वाप्यः तस्य मरणे श्राद्धादि कर्मणि पिण्डप्रदानं कर्तुम् अयं समर्थो भवति, अस्यापि श्राद्धाधिकारः वर्तते। तस्मात् अनेन साकं तेषां तैः साकम् अस्यापि निर्वाप्य सापिण्ड्यं वर्तते। आशौचं भवत्येव। गुरुः मृतश्चेत् त्रिरात्रं सापिण्ड्यं त्रिरात्रम् आशौचम् अनुष्ठीयते। तद्वदेव तयोः साकं सम्बन्धः वर्तते चेत् पक्षिण्याशौचम् अनुष्ठेयम् इति कुत्रचित् प्रतिपादितं नास्ति। त्रिरात्राशौचं पितृसमान योगक्षेमत्वं तेषु वर्तते इति हेतोः तैः साकम् आशौचं भवत्येव। तस्मात् त्रिरात्राशौचम् अनुष्ठेयमिति तत्र यावान् सम्बन्धः वर्तते तं सम्बन्धं पुरस्कृत्य एवं स्वदेश विदेश भेदं च पुरस्कृत्य देशभेदं च पुरस्कृत्य स्वगृहे मृते सति त्रिरात्रं भवेत्, अन्यदेशे मृतश्चेत् पक्षिणी भवति इत्यादिना आशौचस्य भेदः शास्त्रे प्रतिपादितः। त्रिरात्रं वा भवतु पक्षिणी वा भवतु आशौचं तु वर्तते इत्येव। सद्यस्नानेन शुद्धिः इत्युक्तावपि किञ्चित् आशौचं तन्निष्ठं भवति इति वक्तुम् अस्माभिः शक्यते। किञ्चित् आशौचं वर्तते एव। तस्मात् तच्च आशौचं कथं भवति इति प्रश्ने कृते निर्वाप्य सापिण्ड्यात् तच्च आशौचं भवति इति शास्त्रकारैः तत्र सामान्यतया प्रतिपादितं वर्तते। एवञ्च तत्र अवयवसापिण्ड्यस्यैव अपरं नाम चूडसम्बन्धान्वयसापिण्ड्यम् इति। चूडसम्बन्ध अन्वयसापिण्ड्यमिति अवयवसापिण्ड्यस्यैव नाम प्रतिपादितम्। एवं मुक्ताहार सापिण्ड्यमिति अन्यच्च सापिण्ड्यं प्रतिपादितम्। यथा मुक्ताहारः भवति अस्माभिः कंठे धार्यते तद्वतु आशौचमेकं नाम तत्र सापिण्ड्यमेकं प्रतिपादितं शास्त्रकारैः। तत्र परस्परं तत्र मुक्ताहारे विद्यमान मुक्तानां मध्ये मौक्तिकानां मध्ये यः सम्बन्धः भवति तस्मात् ये ये तत्र स्ववंशे जाताः पुरुषाः तेष्वपि कश्चन सापिण्ड्यं भवति। तेषां च परस्परं मुक्ताहारे मौक्तिकानां यथा सम्बन्धः तद्वत् सम्बन्धः भवति। तस्मात् तत्र मुक्ताहार सापिण्ड्यमिति तत्र शास्त्रे प्रतिपादितं। तत्रैव उक्तं मुक्ताहार सापिण्ड्यं मुक्ताफलानां हारवत् सापिण्ड्यम् इत्यादिना। तत्र ग्रीवामारभ्य नाभिपर्यन्तं हारस्य आद्यन्तभूते ग्रीवानाभिस्थाने सूत्रस्य मुक्ताफलद्वयसन्तानस्य हृदय अप्रवेशरूपः कश्चन मेलनाभावः वर्तते। तथा मूलपुरुषमारभ्य कूटस्थः कश्चन भवति तमारभ्य उभयोः सन्तत्योः पंचमस्थाने कन्याद्वयं पंचमस्थाने तस्माच्च उत्पन्नं पुत्रद्वयं वर्तते तत्तु षष्ठं भवति। एवञ्च तस्मात् उत्पन्नौ कन्या पुत्रश्च कन्या उत्पन्ना पुत्रश्च उत्पन्ना। इदानीम् इदं सप्तमं भवति कूटस्थात्। अत्र पंचमयोः सापिण्ड्यं वर्तते, षष्ठयोः विच्छेदः जातः। एवं षष्ठयोः विच्छेदः कथं भवति इत्युक्तौ मूलपुरुषमारभ्य मातृतः षष्ठत्वात् एवं मातृतः षष्ठत्वात् तत्र पंचमात् सप्तमादूर्ध्वं मातृतः पितृतस्तथा इति स्मृतिवाक्यात् तत्र पंचमात् सापिण्ड्यनिवृत्तिः भवति इत्युक्तौ षष्ठात् सापिण्ड्यनिवृत्तिः इत्येव वक्तव्यं न तु पंचमात् इति। तस्मात् षष्ठमपुरुषत्वम् अस्मिन् वर्तते इति तत्र सापिण्ड्यनिवृत्तिः भवति।
एवञ्च सापिण्य विच्छेदः षष्ठे उक्तम् एवं सप्तमयोः पुनः सापिण्य निवृत्तिः न भवति कथमित्युक्तौ तयोः मूलपुरुषादारभ्य पितृतः सप्तमत्वं वर्तते अत्र कन्या जाता इत्युक्तत्वात् सा च कन्या पंचमात् बहिर्भूता भवति इति तत्र पंचमपुरुषेषु अनन्तर्भूता भवति इति तस्याः साकं सापिण्य विच्छेदः जातः एवं तत्रैव पुत्रः एकः जातः तस्मात् अन्यः कश्चन पुत्रः जातः एवं पुत्री तत्र पुत्रः पुत्रिका इति षष्ठे सप्तमे उभयत्रापि उक्तं तस्मात् अन्यः कश्चन पुत्रः जातः तेन कूटस्थात् सः सप्तमः भवति तस्मात् तत्र सापिण्य विच्छित्तिः न भवति इति इत्यादिरीत्या मुक्ताहार सापिण्यमिति एकं सापिण्यं प्रतिपादितम् इदं च सापिण्यम् अवयव सापिण्ये एव अंतर्भवति निर्वाप्य सापिण्यमिति कश्चन इतः पूर्वं प्रतिपादितरीत्या कश्चन विशेषः सापिण्यः उक्तः तत्र तथैव तत्र मातुलकन्या परिणय निषेधः शास्त्रकारैः कथं प्रतिपादितुं शक्यते तत्र माधवाचार्याणाम् अभिप्रायः कः तत्र मंत्रार्थः कथं तैः वर्णितः एवं संस्कार प्रकाश संस्कार दीपक एवं सापिण्य दीपक सापिण्य तत्व इत्यादि ग्रंथेषु तस्य मंत्रस्य कथम् अर्थः प्रतिपादितः एवं दाक्षिणात्यैः मातुलसुता परिणयनं क्रियते तत्र माधवाचार्यैः स च पक्षः कथं समर्थितः इत्यादयः विषयाः अपि अत्रैव मया वक्तव्याः इति चिन्तितं परन्तु भवदुक्तरीत्या पञ्चनिमेषेष्वेव इदं समापितुम् इच्छामि तत्र योनिसम्बन्धः इति इतोपि पञ्चनिमेषाः दत्ताः किल नाम इदानीमहं पत्रसमर्पकः भवन्तः अध्यक्षरूपेण सन्ति इति एवं किल एवमेव पञ्चनिमेषेषु नाम बहु वक्तव्यमिति एवमेव एवं मां विस्मरन्तु भोः किमर्थम् एवं नाम योनिसम्बन्धः एव तत्र प्रयोजकः भवति सापिण्ड्ये नाम अवयव अन्वय सापिण्ड्यमिति एकं सापिण्ड्यमुक्तं निर्वाप्य सापिण्ड्यमिति अपरं सापिण्ड्यमुक्तं निर्वाप्य सापिण्ड्ये तु येन साकं यावान् सम्बन्धः वर्तते नाम तत्र तयोर्मध्ये गुरुशिष्यसम्बन्धो वा अथवा दातृप्रतिगृहीतृसम्बन्धो वा एवं वक्तुं शक्यते दातृप्रतिगृहीतृसम्बन्धः दत्तके तथा वर्तते इति हेतोः एवञ्च तत्र मित्रसम्बन्धः एवं एतान् सम्बन्धान् पुरस्कृत्य निर्वाप्य सापिण्ड्यमेकमुक्त्वा तस्मिन् सापिण्ड्ये अयम् अन्तर्भूतः इति अनेन साकं सापिण्ड्य तत्र सम्बन्धः विवाहादि सम्बन्धः न कर्तव्यः इति अस्माभिः वक्तुं शक्यते परन्तु अवयव अन्वय सापिण्ड्ये महान् विचारः अस्ति तं सापिण्ड्यं पुरस्कृत्यैव पूर्वं मन्त्रार्थः तत्र प्रतिपादितः मया अवयव सापिण्ड्यं पुरस्कृत्य तत्र अवयव सापिण्ड्ये कः सम्बन्धः भवति इत्युक्तौ योनि सम्बन्धः भवति इति प्रतिपादितं स च योनि सम्बन्धः त्रिधा वर्तते मुख्यः योनि सम्बन्धः इति एकः पक्षः एवं आरोपितः योनि सम्बन्धः अन्यः वर्तते एवं तृतीयः योनि सम्बन्धः अन्यथा वर्तते नाम सापिण्ड्यं द्विधा भवति इति पूर्वं मया यत् प्रतिपादितम् अवयव सापिण्ड्य निर्वाप्य सापिण्ड्य रूपेण तच्च सापिण्ड्य भेद प्रदर्शकं भवति परन्तु अवयव सापिण्ड्ये पुनः सापिण्ड्यं त्रिधा भवति विवाह सापिण्ड्यं दाय सापिण्ड्यम् एवं आशौच सापिण्ड्यम् इति तत्र योनि सम्बन्धः एव मुख्यः भवति स च योनि सम्बन्धः मुख्य आरोपित तृतीय रूपेण त्रिधा वर्तते तत्रैव वदामि तत्र विवाह सापिण्ड्यम् इत्युक्तौ सापिण्ड्यम् एकदैव सर्वथा भवति न त्रिधा भवति इति शास्त्रकारैः सर्वत्र उच्यते परन्तु तल्लक्षणम् आलोच्य यदि अस्माभिः भेदः वक्तुं शक्यः तर्हि एवमेव भेदः वक्तुं शक्यते तत्र विवाह सापिण्ड्य दाय सापिण्ड्य आशौच सापिण्ड्य भेदम् उक्त्वा अहं विरमामि अन्योपि विषयः वर्तते तत्र
व्यासज्यवृत्ति उभयनिरूपितं सापिण्यं कथं भवति तत्र किमर्थं नोच्यते इत्यादिना महान् विषयः तत्र वर्तते तत्तु पत्रे समर्पयामि। अत्र विवाह योनिसम्बन्धविषये तत्र विवाह अन्वयस्यैव सापिण्ड्यपदार्थतया पिण्डपदार्थान्वयकर्मणि विवाहादीनाम् अप्रयोजकत्वात् तदनपेक्षम् एकक्रिया एकपिण्डान्वयवत्सु सर्वेषु पुरुषेषु सापिण्ड्यव्यवहारस्य एकेनैव रूपेण प्रवर्तनीयत्वात् एकमेव सापिण्ड्यम् इति वक्तुं शक्नुमः। अथापि यावतान् दायक्रमे दायभागित्वेन अपेक्षा तदनुगतमेव सापिण्ड्यं दाये अस्माभिः द्रष्टुं शक्यते। एवं यावतां सपिण्डानां परस्परम् आशौचभागित्वं प्रतिपद्यते तावत् मात्रानुगतं सापिण्ड्यम् आशौचे अस्माभिः द्रष्टुं शक्यते। तत्र सगोत्र विगोत्र साधारणरूपेण सापिण्ड्यं त्रिधा वर्तते। सगोत्र सापिण्ड्यम् इति एकं सापिण्ड्यं, विगोत्र सापिण्ड्यम् इति अपरं सापिण्ड्यम्, एवं साधारण सापिण्ड्यम् इति तृतीयं सापिण्ड्यम्। पूर्वं यमः विवाह तत्र शरीर अवयवान्वय सापिण्ड्ये तत्र सगोत्र सापिण्ड्यं प्रदर्श्य यम्या साकं सम्भाषणं कृतवान्। एवं विगोत्र सापिण्ड्यमपि भवति। एवं साधारणं सापिण्ड्यं च अन्यत् एकं वर्तते। तत्र सगोत्र विगोत्र साधारण सापिण्ड्येषु अनेकेषु स्थलेषु सगोत्र सापिण्ड्यं नाम यैः साकं गोत्रसम्बन्धः वर्तते तद् एकं सापिण्ड्यमिति। यैः साकं गोत्रसम्बन्धः न भवति परन्तु अवयवसम्बन्धः भवति, यथा भागिनीकेन अथवा तत्र विवाहानन्तरं तत्र भावुकेन एतैः साकम् अवयवसापिण्ड्यो न भवति। अथापि विगोत्रसापिण्ड्यं नाम गोत्रैक सापिण्ड्यमिति वक्तुं न शक्यते। विगोत्राः ते सर्वेपि, अथापि तैः साकं तत्र कन्याद्वारा सापिण्ड्यं वर्तते इति हेतोः ते विगोत्रसपिण्डाः इत्युच्यन्ते। एवञ्च तत्र साधारणं तृतीयं सापिण्ड्यं नाम यैः साकं सप्तपुरुषाः सपिण्डाः भवति इत्युक्तं। देवभाजश्चतुर्थाद्याः पित्राद्याः पिण्डभागिनः पिण्डतः सप्तमस्तेषां सापिण्ड्यं साप्तपौरुषम् इत्यादि रीत्या तदुपरि ये वर्तन्ते नाम समानोदक सगोत्रादयः तैः साकमपि सापिण्ड्यं वर्तते, तत्तु साधारणं सापिण्ड्यम् इत्यपि वक्तुं वयं प्रभवामः। एवञ्च गुरुशिष्यादयः ये वर्तन्ते तेषां विद्यमानं सापिण्ड्यमपि सापिण्ड्यमित्येव वक्तुं साधारणं सापिण्ड्यम् इति वक्तुं प्रभवामः। एवं योनिसम्बन्धः विवाहसापिण्ड्ये भो नाम नाम गोत्रसाङ्कर्ये वा अथवा वर्णसाङ्कर्ये वा परन्तु सापिण्ड्यं वर्तते इत्येव, सापिण्ड्यं वर्तते इत्येव वक्तव्यं। तथापि सापिण्ड्यं वर्तते इत्येव वक्तव्यं। सापिण्ड्यस्य विच्छित्तिः कर्तुं न शक्यते। यदा सः मृतः अथवा मृतवत् सः यदा भाव्यते अस्माभिः तदानीमेव तेन साकं सापिण्ड्यविच्छित्तिः भवति। मृतवत् भाव्यते इत्यस्य कोऽर्थः इत्युक्तौ यदा घटश्राद्धादिकं तमुद्दिश्य क्रियते, अयं पतितः धर्मात् पतितः तस्मात् अयम् अस्माभिः त्याज्यः इति निश्चित्य परिषदनुज्ञां स्वीकृत्य यदा तमुद्दिश्य घटश्राद्धादिकं घटश्राद्धं क्रियते तेन साकं सापिण्ड्यविच्छित्तिः भवति। यतोहि सः मृतः इति दशाः पर्यन्तं तिरोधिकदानं कर्तव्यम् इत्युक्तम्, एकोद्दिष्टपर्यन्तमपि कर्म कर्तव्यम् इति उक्तमेव। तस्मात् तेन साकं सापिण्ड्यविच्छित्तिः भवति। यदा यावत्पर्यन्तम् एतत् न क्रियते तावत्पर्यन्तं तु सापिण्ड्यं वर्तते इत्येव शास्त्रे प्रतिपादितम्। एवञ्च दायसापिण्ड्यं नाम यत्र दायविभागे अपुत्रस्य धनं दुहितृगामी, अपुत्रस्य धनं भार्यागामी, तदभावे दुहितृगामी, तदभावे भ्रातृगामी इत्यादिना विष्णु स्मृतौ एवं अन्यत्रापि सर्वेषु ग्रन्थेषु दायं तत्र स्वीकर्तुम् अयं योग्यः भवति, अयमधिकारी भवति इति रीत्या पूर्वाभावे परस्परः दायभाग् भवति इति प्रतिपादितं। तस्मात्
तत्र येन साकं सापिण्यं वर्तते यावत्पर्यन्तं सापिण्यं वक्तुं प्रभवामः सप्तपुरुषेषु तावत्पर्यन्तं दायभाजः भवन्ति ते सर्वेपि परस्परमिति शास्त्रे प्रतिपादितम्। एवं तृतीयं सापिण्यम् आशौचसापिण्यम्। अत्रैव महान् विचारः वर्तते। तत्र आशौचसापिण्ये एव केषाञ्चन विषये संक्षेपः नाम संकोचः उक्तः सापिण्ये। केषां विषये यत्र संकोचः वास्तवतया प्रतिपादितुं शक्यते तत्र तु संकोचः शास्त्रेण प्रतिपादितः। अन्यद्वारा सापिण्य प्रवृत्तिः एव भवति इति तत्र आशौचसापिण्ये विचाराः बहुधा प्रतिपादिताः वर्तन्ते। एकैकं विषयं नाम योनिसम्बन्धे मुख्य योनिसम्बन्धं स्वीकृत्य आरोपित योनिसम्बन्धं स्वीकृत्य साधारण तृतीय योनिसम्बन्धं स्वीकृत्य मुख्य सापिण्ये तत्र मुख्य योनिसम्बन्धे विवाहसापिण्यं कथं भवति दायसापिण्यं कथं भवति आशौचसापिण्यं कथं भवति इति एवं आरोपित योनिसम्बन्धे नाम योनिसम्बन्धः तत्र न भवति आरोपितः भवति नाम पुत्रत्वेन अमुं गृह्णामि इति तत्र दत्तक प्रयोगे दत्तकस्वीकार प्रयोगे अनेन संकल्पः क्रियते। अथवा कश्चन पुरुषः वर्तते तस्य पुत्रद्वयम् अस्ति इदानीं तृतीयः पुत्रः जनिष्यमाणः अस्ति तदानीं तु तं पुत्रं मह्यं यच्छ इति यदि अयं प्रार्थयति तदानीं सोऽपि अङ्गीकरोति तदानीं तु सः पुत्रः गर्भावस्थायामेव दत्तः भवति। तस्मिन् पुत्रे आरोपितसापिण्यं वक्तुं शक्यते। प्रतिगृहीतृगृहे किञ्चित् सापिण्यं वर्तते एवं स्वगोत्रे तत्र जनककुलेपि सापिण्यं वक्तुं शक्यते। एवं गोत्रद्वये सम्बन्धभागित्वं हि तस्य भवति नाम व्यानुष्यायिणत्वं गोत्रद्वये सम्बन्धभाग् भवति सः पुरुषः तत्र आरोपितसापिण्यमपि वर्तते। तस्मिन् आरोपिते सापिण्ये पुनः विवाहसापिण्यं कथं प्रचलति दायसापिण्यं कथं प्रचलति आशौचसापिण्यं कथं भवति इति एवं साधारणे योनिसम्बन्धे साधारणयोनिसम्बन्धः इति तत्र विप्रकृष्टाः ये भवन्ति तैः साकं तत्र सापिण्डेष्वपि सन्निकृष्टसपिण्डाः विप्रकृष्टसपिण्डाः सगोत्रसपिण्डाः असगोत्रसपिण्डाः सगोत्रेषु पुनः सन्निकृष्टाः विप्रकृष्टाः इत्यादिना विगोत्रेष्वपि सन्निकृष्टाः सपिण्डाः केचन प्रतिपादिताः। तेषु सपिण्डेषु कथं तत्र पुनः विवाहसापिण्यं भवति दायसापिण्यं भवति आशौचसापिण्यं भवति इति अस्माभिः वक्तुं शक्यते। अनेन किम् इदानीम् अस्माभिः वक्तुं शक्यते तत्र विज्ञानं किं वर्तते शास्त्रवाक्यार्थरूपेण शास्त्रवचनान्येव अत्र भवता प्रतिपाद्यन्ते तत्र किम् आशौचं तत्र सापिण्यविज्ञानं किं भवता प्रदर्शितम् इति भवद्भिः वक्तुं शक्यते। अत्र वदामि शास्त्रे उक्तं DNA इति इदानीं लोके तत्र आधुनिकैः बहुभिः उच्यमानं वर्तते। तत् DNA यावत्पर्यन्तं स्वशरीरे भवति नाम यावद्भिः पुरुषैः साकम् अस्य प्रवृत्तिः अथवा अस्य सम्बन्धः वर्तते तावत्पर्यन्तमेव तत्र सापिण्यं शास्त्रे प्रतिपादितम्। आधुनिकैश्च सप्तपुरुषात् अनन्तरं DNA न लभ्यते वक्तुं न शक्यते इत्येव प्रतिपाद्यते। तत्र DNA अस्माकं शास्त्रे कथं प्रतिपादितम् इत्युक्तौ चन्द्रात् सूर्यात् प्रपितामहस्य प्रपितामहात् प्रपितामहस्य पितामहात् प्रपितामहात् प्रपितामहस्य पितुः एवं पितामहात् पितुश्च काश्चन कलाः गर्भावस्था काले एव स्वीक्रियन्ते नाम गर्भः कथं भवति इत्युक्तौ एताभिः कलाभिः युक्तः एव तत्र गर्भे रेतो विशेषः भवति। तस्मादेव बुद्बुदाकारः कर्कन्ध्वाकारः तदनन्तरं पिण्डः तदनन्तरं शरीरे अवयवविशेषाः एवं भवन्ति। गर्भोपनिषद्रीत्या तत्र पिण्डस्य वृद्धिः भवति इति प्रतिपादितम्। तस्मात् यावत्पर्यन्तम् अस्य पूर्वपुरुषाणां सम्बन्धः वक्तुं शक्यते शास्त्रे यावत्पर्यन्तम् उक्तं तावत्पर्यन्तमेव तत्र सापिण्ड्यं प्रचलति इति एको विशेषः। अपरश्च विशेषः तत्र मातृतः 4 धातवः पितृतः 3 धातवः मिलित्वा 7 धातवः गर्भे प्रविशन्ति
शुक्रे द्वारा इति शास्त्रे प्रतिपादितं मातृतः चत्वारः पितृतः त्रयः इत्यादिना तस्मात् तत्र सप्तधातु उभयोः मिलित्वैव नाम शुक्रे यथा शुक्रपातः गर्भे भवति तस्मिन्नेव शुक्रे तत्र पितृद्वारा त्रयः एवं यथा तत्र इदञ्च शुक्रं शोणित संसर्गेणैव पिण्डरूपेण भवति किल तस्मात् शोणिते चत्वारः धातवः इति शुक्रशोणित युक्तः गर्भः इत्युक्तत्वात् शोणिते चत्वारः शुक्रे त्रयः आहत्य सप्तधातवः सम्पद्यन्ते इति प्रतिपादितम् स्त्रियाः यद्वर् शोणितस्य सम्पर्कादेव पितृ पितृसम्बन्धः एव अधिकतया भवति आत्मा वै पुत्रनामासीति उक्तत्वात् पुमान् पुंसोऽधिके शुक्ले स्त्री भवत्यधिके स्त्रियाः इत्यादिना तत्र पुरुषशुक्र विशेषादेव पुत्रः वा पुत्रिका वा भवति इत्युक्तं पितृसम्बन्धः एव अधिकः भवति धातवः चत्वारो वा भवतु त्रयो वा भवतु चत्वारः धातवः वर्तन्ते इति हेतोः अधिकतया धातवः प्रविष्टाः इति मातुस्सम्बन्धः अधिकः भवति इति वक्तुं न शक्यते तत्र पुरुषप्रतिपादिक तत्र पुरुषजननार्थं तत्र यः शुक्रविशेषः आवश्यकः भवति स च शुक्रविशेषः पुरुषादेव गच्छति तस्मिन्नेव शुक्रे त्रयः धातवः सम्पद्यन्ते तस्मात् शुक्राधिक्यादेव पुरुषः भवति अथवा शुक्राधिक्यादेव स्त्री च भवति इत्युक्तं सर्वत्रापि आधिक्यं पुरुषस्यैव तस्मात् उभयोः कस्य आधिक्यं भवति मातृतः चत्वारः धातवः गच्छन्ति इत्युक्तौ तत्र मातुस्सम्बन्धः अधिकः अस्ति इति न प्रतिपादितं शुक्र आधिक्यादेव पुरुषसम्बन्धः भवति इत्युक्तत्वात् तत्र विशेषः भवति इत्यपि शास्त्रे प्रतिपादितं तत्रापि कलाः कथं गच्छन्ति औषधीभ्यः काश्चन कलाः जायन्ते ताश्च कलाः गर्भे प्रविशन्ति इत्युक्तं तेन को लाभः इत्यादिना कश्चन विचारः तत्र अस्माभिः विज्ञानरूपेण कर्तुं शक्यते एवं सापिण्ड्यमेरुः गोत्रमेरुः योनिमेरुः इति मेरुत्रयम् अस्माभिः निर्मातुं शक्यते तत्रापि सम्बन्धविशेषाः सम्यक् नाम तत्र वाक्य अभावेपि तस्य मेरोः दर्शनेनैव अस्माभिः सम्यक् ज्ञातुं प्रभवते तस्यापि निर्माणं कर्तुं शक्यते इति उक्त्वा विरमामि विस्तरात् धन्यवादाः।